श्री आदिवाराहि कवचम्। अस्य श्रीवाराहि कवचमन्त्रस्य त्रिलोचन ऋषिः, अनुष्टुप् छन्दः, श्री आदिवाराहि देवता, क्लौं बीजं, स्वाहा शक्तिः, ऐं कीलकम्। अभीष्टसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णु सुरेन्द्रादिमातृ भैरव सेविताम् हारनूपुरकेयूर वलयेरूपशोभितां ज्वलन्मणिकण प्रोदमुकुटोज्ज्वल शोभितां शास्त्राण्यस्त्राणि सर्वाणि स्वकार्यकरणानि च करैः संस्थैर्विविधैर्बिभ्रतीं मुचलं हलम्। वाराहि देवी कवचं भुक्तिमुक्तिफलप्रदम् पठेत् त्रिसन्ध्यां रक्षार्थं रोगशत्रु निकृन्तये। मेघश्यामऋषिं मनोकरकुचां नेत्रत्रयो भासितां कोलास्यां शशिशेखरामशलिदैः दंष्ट्रादलैः शोभितां बिभ्राणां स्वकराम्बु जैरशिलतां शर्मासि भाषं शृणिं। वाराही मनुचिन्तये हफ़राहरूढां शुभालङ्कृताम्। ॐ वार्ताळि मे शिरः पातु वाराहि बालमुत्तमम्। नेत्रे वराहवदना पातु कर्णौ तदान्तिनी। रुन्दिनी नासिका पातु मुखं पातु सुजम्भिनी। पातु मे मोगिनी जिह्वां स्तम्पिनी कण्डमातरात्। स्कन्धौ पञ्चमी पातु भ्रुवै महिषवागिनी। सिंहारूढा करेळः पातु कुक्षौ कृष्णमुखी सदा। हलायुतं च वक्षश्च मध्यमे मुसली मम। नाभीं तु शङ्गिनी पातु पृष्ठदेशेदु चक्रिणी। कङ्गिणी पातु घट्यां तु मेट्रयोः पातु केटकी। कुदं शक्रोटिनी पातु जगनं स्तम्पिनी तदा। शाण्डोञ्चण्डाशवूरुष जानुनी चत्रुमर्धिनी। जङ्गात्वयोर्भद्रकाली चामुण्डा कुल्पयर्दोर्त्वयोः। पादौ ततङ्गुली सैव पादुशोन्मत्तभैरवी। सर्वाङ्गं सततं पातु कालसन्दीपिनी मम। वाराहि कवचं दिव्यं सर्वसिद्धिप्रदायकम् सर्वशत्रुक्षयकरं सर्वकार्यकरं शुभम्। अस्य श्रीमहावाराहि महामन्त्रस्य धरणीवराह ऋषिः, प्रगदिच्छन्दः, वाराहि देवता। क्लौं बीजं ऐं शक्तिः ह्रीं कीलकम् ॐ ऐं क्लौं ॐ नमो भगवते वार्ताळि वार्ताळि हृदयं वाराहि वाराहि वराहमुखि वराहमुखि शिरसे अन्धे अन्दिनी नमः रुन्दे रुन्दिनी नमः शिखा जम्बे जम्बिनी नमः मोहे मोहिनी नमः कवच सर्वदुष्टप्रदुष्टानां सर्वेषां वाक्चित्तचक्षुर्मुखगति जिह्वास्तम्पनं कुरु कुरु कनिष् शीघ्रं वश्यं करतल अस्त्राय भट् ऐं क्लौं टः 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 हुं भट् स्वाहा इति दिग्बन्धः। अस्य श्री वराहिकवचस्य त्रिलोचन ऋषिः अनुष्टुप्छन्दः श्री वाराहिदेवता औं बीजं क्लौं शक्तिः स्वाहा इति कीलकम्। मम सर्वशत्रुनाशार्थे जपे विनियोगः। ध्यानं ध्यात्वेन्द्रनीलवर्णाभां चन्द्रसूर्याग्निलोचनां विधिविष्णु हरीन्द्रादि मातृभैरव सेवितां ज्वलन्मणिगणप्रोक्त मकुटामाविलम्बिताम् अस्त्रशस्त्राणि सर्वाणि तत्तत् कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रतीं मुशलं हलं पात्वा हिंस्रं हि कवचं भुक्तिमुक्ति फलप्रदम्। पठेत्त्रिसन्ध्यं रक्षार्थम घोरशत्रुनिवृत्तिं वार्ताळि मे शिरः पातु घोराहि बालमुत्तमम्। नेत्रे वराहवदना पादुकर्णौ ददाञ्जनी घ्राणं मे रुन्धिनी पादु मुखं मे पादु जन्दिनी पादु मे मोहिनी जिह्वां स्तम्पिनी कण्ठमादरात् स्कन्धौ मे पञ्चमी पादु भुजौ महिषवाहना सिंहारूढाकरो पादु कुचौ कृष्णकिरुतूञ्चिता नाभिं च शङ्खिनी पादु पृष्ठदेशे तु चक्रिणी खड्गं पादु च घट्यां मे मढ्रं पादु च भेदिनी कुदं मे क्रोधिनी पादु जघनं स्तम्पिनी तदा चण्डो गण्डशोरुयुगं जानुनी शत्रुमर्धिनी जङ्घाद्वयं भद्रकाली महाकालीश कुल्फयोः पादाद्यङ्गुलीपर्यन्तं पादुषोन्मत्त भैरवी सर्वाङ्गं मे सदा पादु कालसङ्कर्षणी तदाह युक्ता युक्ता स्थितं नित्यं सर्वपापा प्रमुच्यते सर्वे समर्थ्य संयुक्तं भक्तरक्षण तत्परं समस्तदेवता सर्वं सव्यं विष्णूल्यपुरार्तने सर्वशत्रुविनाशाय कलिना निर्मतं पुरा सर्वभक्तजनाश्रित्य सर्वविद्वेषसंहतीः वाराहि कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः तथाविधं भूतगणान् स्पृशन्ति गदाचनः अटदशत्रुशोरादि ग्रहादोषाश्च शम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्षमेव लोचनम्। तताङ्गमेव वाराहि रक्षा रक्षति सर्वथा। इति श्री महा आदिवाराहि कवचस्तोत्रं सम्पूर्णम्।